अतुलित बलधामं स्वर्णशैलाभदेहं दनुजवन कृशानुं ज्ञानिनामग्रगण्यम् सकलगुणनिधानं वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि। नमस्ते नमस्ते महावायुसूनो नमस्ते नमस्ते भविष्यद्विधाता नमस्ते नमस्ते सदाभीष्टदातर नमस्ते नमस्ते निशं राम भक्तः मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये श्रीरामदूतं शरणं प्रपद्ये श्रीरामदूतं शरणं प्रपद्ये। मानञ्जनी सूनुर्वायुपुत्रो महाबलः रामेष्ठः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनधान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ ब्रह्मांड पुराणान्तर्गते नारद अगस्त्य संवादे श्रीरामचंद्र कथितं पंचमुख्येकमुखी हनुमत्कवचम्। ॐ तत्सत्। स्वाहा। ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् फट् स्वाहा। स्वाहा। ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। रोकड़नाथ हनुमान जी महाराज की जय। ओ
શ્રી કષ્ટભંજન દેવની